हिरण्यो नाभः सुतपाः पद्मनाभः प्रजापतिः अमृत्यः सर्वदृक्सिंहः सन्धाता सन्धिमानस्थिराः अजोः दुर्मः सणसस्ता वृषोतात्मा सुरारिहाम् गुरुर्गुरुर्तमो धाम सत्यः सत्यं पराक्रमः निमिषो नमिषः सग्री वाचस्पतिरुदारधिः अग्रणी ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रामूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृतात्मा संवृतः संप्रमर्दनः अहः संवर्तको वर्णी रणीलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वधृक् विश्वभुक् विभुः सदकर्ता सत्कृतुः साधु जह्नो नारायणो नरः असंख्ये